श्री गणेशाय नमः। ॐ श्री परमात्मने नमः। श्री राधा कृष्णाभ्यां नमः। नमो भगवते वासुदेवाय। श्रीमद्भागवते महापुराणे दशमस्कन्धे पूर्वार्धे चतुर्थोऽध्यायः। श्री शुक उवाच। बहिरन्तः पुरद्वारः सर्वाः पूर्ववदावृताः। ततो बालध्वनिं श्रुत्वा गृहपालाः समुत्थिताः। ते तु तूर्णमुपव्रज्य देवक्या गर्भजन्मतत् आचख्युर्भोजराजाय यदुद्विग्नः प्रतीक्षते। सकल्पात् तूर्णमुत्थाय कालोऽयमिति विह्वलः। सुतिगृहमगात् तूर्णं प्रस्खलन् मुक्तमूर्धजः। तमाह भ्रातरं देवी कृपणा करुणं सति। स्नुषेयं तव कल्याण स्त्रियं मा हन्तुमर्हसि। बहवो हिंसिता भ्रातः शिशवः पावकोपमाः। त्वया दैवनिसृष्टेन पुत्रिकैका प्रदीयतां। नन्वहं ते ह्यवरजादिना हतसुता प्रभो। दातुर्महसि मन्दाया अङ्गे मां चरमां प्रजाम्। श्रीशुक उवाच। उपगुह्यात्मजामेवं रुदत्यादिनदीनवत्। याचितस्तां विनिर्भर्त्स्य हस्तादाचिच्छिदे खलः। तां गृहीत्वा चरणयोर्जातमात्रां स्वसुसुताम्। अपोथयच्छिलापृष्ठे स्वार्थोन्मूलितसौहृदः। सा तद्धस्तात् समुत्पत्य सद्यो देव्यम्बरं गता। अदृश्यतानुजा विष्णोः सायुधाष्टमहाभुजा। दिव्यस्त्रगम्बरालेपरत्नाभरणभूषिता। धनुःशूलेषु चर्मासि शङ्खचक्रगदाधरा। सिद्धचारणगन्धर्वैरप्सरः किन्नरोरगैः। उपाहृतोरुबलिभिः स्तूयमानेदमब्रवीत्। किं मया हतया मन्दजातः खलु तवान्तकृत्। यत्र क्व वा पूर्वशत्रुर्माहिंसिः कृपणान् वृथा। इति प्रभाष्य तं देवी माया भगवती भुवि। बहुनामनिकेतेषु बहुनामा बभूवः। तया भीतमाकर्ण्य कंसः परमविस्मितः। देवकीं वसुदेवं च विमुच्य प्रश्रितोऽब्रवीत्। अहो भगिन्यहो भाम मया वां बत पाप्मना। पुरुषाद इवापत्यं बहवो हिंसिताः सुताः। सत्वहं त्यक्तकारुण्यस्त्यक्तज्ञाति सुहृत्खलः। कान् लोकान् वै गमिष्यामि ब्रह्महेव मृतश्वसन्। दैवमप्यनृतं वक्ति न मर्त्या एव केवलं। यद्विश्रम्भादहं पापः स्वसुर्निहतवाञ्छिषुन्। मा शोचतं महाभागावात्मजान् स्वकृतं भुजः। जन्तवो न सदैकत्र दैवाधीनास्तदासते। भुवि भौमानि भूतानि यथा यान्त्यपयान्ति च। नायमात्मा तथैतेषु विपर्येति यथैव भूः। यथा नेवं विदो भेदो यत आत्मविपर्ययः। देहयोगवियोगौ च संसृतिर्न निवर्तते। तस्माद् भद्रे स्वतनयान् मया व्यापादितानपि। मानुषोचयतः सर्वः स्वकृतं विन्दते वशः। यावद्धतोऽस्मि हन्तास्मीत्यात्मानं मन्यते स्वदृक्। तावत् तदभिमान्यज्ञो बाध्यबाधकतामियात्। क्षमध्वं मम दौरात्म्यं साधवो दिनवत्सलाः। इत्युक्त्वा श्रुमुखपादौ श्यालः स्वस्त्रो रथाग्रहीत्। मोचयामास निगडाद् विश्रब्धः कन्यका गिरा। देवकीं वसुदेवं च दर्शयन्नात्मसौहृदं।
भ्रातुर्समनुतप्तस्य क्षान्त्वा रोषं च देवकी व्यसृजद्वसुदेवश्च प्रहस्य तमुवाचः। एवमेतन्महाभाग यथा वदसि देहिनाम् अज्ञानप्रभवाहन्दिः स्वपरेति विदायतः शोकहर्षभयद्वेषलोभमोहमदान्विताः मिथो घ्नन्तं न पश्यन्ति भावैर्भावं पृथग्दृशः। श्रीशुक उवाच। कंस एवं प्रसन्नाभ्यां विशुद्धं प्रतिभाषितः देवकी वसुदेवाभ्यामनुज्ञातो विशद्गृहं तस्यां रात्र्यां व्यतीतायां कंस आहूय मन्त्रिणः तेभ्य आचष्ट तत्सर्वं यदुक्तं योगनिद्रया। आकर्ण्य भर्तुर्गदितं तमूचुर्देवशत्रवः देवान् प्रतिकृतामर्षा दैतेया नातिकोविदाः। एवं चेत्तर्हि भोजेन्द्र पुरग्रामव्रजादिषु अनिर्दशान्निर्दशांश्च अनिष्यामोऽद्यवैशिषुन् किमुद्यमे करिष्यन्ति देवाः समरभीरवः नित्यमुद्विग्नमनसो ज्याघोषैर्तनुषस्तव अन्यस्तस्ते शरव्रातैर्हन्यमाना समन्ततः जिजीविषव उत्सृज्य पलायनपराययुः केचित् प्राञ्जलयो दीना न्यस्तशस्त्रा दिवौकस मुक्तकच्छशिखा केचिद् भीता स्म इति वादिनः न त्वं विस्मृतशस्त्रास्त्रान् विरथान् भयसंवृतान् हंस्यन्यासक्तविमुखान् भग्नचापान् युध्यतः किंक्षेमशूरैर्विबुधैर्संयुगविकथनैः रहोजुषा किं हरिणा शम्भुना वा वनौकसा किमिन्द्रेणाल्पवीर्येण ब्रह्मणा वा तपस्यता तथापि देवा सा पत्न्यान्नोपेक्ष्या इति मन्महे ततस्तन्मूलखनने नियुङ्क्ष्वास्माननुव्रतान् यथा मयोङ्गे समुपेक्षितो नृभिर्न शक्यते रूढपदश्चिकित्सितुं यथेन्द्रियग्राम उपेक्षितस्तथा रिपुर्महान् बद्धबलो न चाल्यते। मूलं हि विष्णुर्देवानां यत्र धर्मः सनातनः तस्य च ब्रह्मगो विप्रास्तपो यज्ञाः सदक्षिणाः तस्मात् सर्वात्मना राजन् ब्राह्मणान् ब्रह्मवादिनः तपस्विनो यज्ञशीलान् गाश्च हन्मो यहवीर्दुगा विप्रा गावश्च वेदाश्च तपः सत्यं दमः शमः श्रद्धा दया तितिक्षा च क्रतवश्च हरेस्तनूः स हि सर्वसुराध्यक्षो ह्यसुरद्विड्गुहाशय तन्मूला देवता सर्वासेश्वरा स चतुर्मुखाः अयं वै तद्वधोपायो यद्रषीणां विहिंसनम्। श्रीशुक उवाच। एवं दुर्मन्त्रिभिः कंसः सह सम्मन्त्र्य दुर्मतिः ब्रह्महिंसां हितं मेने कालपाशावृतोऽसुरः सन्दिश्य साधुलोकस्य कदने कदनप्रियान् कामरूपधरान् दिक्षु दानवान् गृहमाविशत् ते वै रजः प्रकृतयस्तमसा मूढचेतसः सतां विद्वेषमाचेरुरारादागतमृत्यवः आयुश्रियं यशो धर्मं लोकानाशिष एव च हन्ति श्रेयांसि सर्वाणि पुंसो महदतिक्रमः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे चतुर्थोऽध्यायः। श्रीराधाकृष्णाभ्यां नमः। ॐ श्री परमात्मने नमः। ॐ नमो
भगवते वासुदेवाय।